अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। विकसित भारत जी रामजी इत्येतत् विधेयकं विधिरूपम् अवाप्तुं संसिद्धम्। लोकसभायाः पश्चात् राज्यसभायाम् अपि अभ्युपगतम् अभवत् विधेयकम् एतत्। अद्य तावत् संसदः शीतकालिकस्य सत्रस्य अन्तिमं दिनमपि। प्रधानमंत्री नरेंद्र मोदी देशत्रयस्य यात्रां सम्पाद्य प्रत्यावर्तितः स्वदेशम्। ओमान देशस्य सुल्तान हैथम बिन तारिक इत्येतेन प्रधानमन्त्रिणे नरेंद्र मोदिने प्रदत्तम् ऑर्डर ऑफ ओमान इत्येतत् विशिष्टम् अलङ्करणम्। देशद्वयमध्ये व्यापकार्थिक सहभागिता सम्बद्धे पत्रे हस्ताक्षरणमपि जातम्। प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्ल्याम् आयोक्ष्यमाणस्य विश्व स्वास्थ्य संघटनस्य द्वितीये वैश्विक पारंपरिक चिकित्सा शिखर सम्मेलने कुर्यात् संबोधनम्। माय आयुष पोर्टल आयुष्मार्क इत्येतयोः प्रवर्तनमपि युगपत् कुर्यात् तत्र प्रधानमंत्री। बांग्लादेशे पुनरपि जाता हिंसा। युवनेतुः उस्मान हादी इत्येतस्य मृत्योः पश्चात् जातं विरोधप्रदर्शनं तत्र अभवत् उग्रम्। बांग्लादेशस्य चट्टोग्रामे भारतीय सहायकोच्चायोगस्य पार्श्वे अभवत् सविध्वंसमाक्रमणम्। सुरक्षा चिन्ता तत्र प्रवृद्धा। अथ क्रिकेट क्रीडायाः 20-प्रतिविंशति प्रारूप समन्वितायां पञ्चस्पर्धा संवलितायां श्रृङ्खलायाम् अद्य भारत दक्षिण अफ्रीका देशयोः मध्ये स्यात् पञ्चमी स्पर्धा। एकस्पर्धाजयविरुद्धं भारतं श्रृङ्खलायां स्पर्धाद्वयं विजित्य अस्ति अग्रेसरम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेंद्र मोदी देशत्रयस्य यात्रां सम्पाद्य स्वदेशं प्रत्यावर्तितः अस्ति। ध्यातव्यमस्ति यत् इतः पूर्वं प्रधानमंत्री नरेंद्र मोदी ओमानदेशस्य सर्वोच्चसम्मानेन ऑर्डर ऑफ ओमान इत्येतेन अलङ्कृतः जातः। सुल्तान हैथम बिन तारिक इत्येतेन प्रधानमन्त्रिणे एतत् सम्माननं प्रदत्तम्। इतः पूर्वं नेल्सन मण्डेला, राज्ञी एलिजाबेथ, जॉर्डन देशस्य किंग अब्दुल्ला इत्येतादृशाः जनाः अपि एतेन सम्मानेन अलङ्कृताः जाताः सन्ति। तावत् प्रधानमन्त्रिणे साम्प्रतं 39 देशेभ्यः शीर्षपुरस्काराः प्रदत्तं गताः सन्ति। ओमान देशस्य सुल्तान इत्येतेन प्रधानमन्त्रिणे एतत् समेत्य अन्यानि अपि उपायनानि प्रदत्तानि। द्विपक्षस्तरीय आर्थिक सहभागिता विस्तारस्य दिशि एकं प्रमुखं पदक्रमम् अङ्गीकृत्य भारतेन ओमानदेशेन च व्यापकार्थिक सहभागिता सम्बद्धे पत्रे हस्ताक्षरणं विहितम्। ह्यः मस्कत् नगरे प्रधानमंत्री नरेंद्र मोदी ओमानदेशस्य सुल्तान हैथम बिन तारिक इत्यसौ च एतत् सम्बद्धे ज्ञापनपत्रे हस्ताक्षरं कृतवन्तौ। प्रधानमंत्री मोदी ओमानदेशं भारतस्य विकाससहयात्रिणं भवितुम् आमन्त्रितवान्। असौ तत्र समायोजिते वाणिज्यिकमञ्चे अवदत् यत् देशद्वयार्थं निवेशस्य, नवाचारस्य, युगपथनिर्माणस्य च महत्त्वाधायी अवसरः एषः अस्ति इति। तेन उक्तं यत् ऊर्जा, कृषिः, स्वास्थ्यम्, आधारभूतसंरचना, आङ्किकीकरणम् इत्येतेषु विषयेषु देशद्वयेन सम्मिल्य कार्याणि विधातुं शक्यन्ते। भारतं विश्वस्य तृतीयबृहत्तमार्थव्यवस्था भवितुं द्रुतगत्या प्रवर्धमानम् इत्यपि तत्र प्रधानमन्त्रिणा सबलमुद्घुष्टम्। गत 11 वर्षेषु भारतेन न केवलं नीतिषु प्रत्युत आर्थिकपरिदृश्येषु अपि परिवर्तनं विहितमस्ति इत्यपि प्रधानमन्त्री सबलमुक्तवान्। आज बिजनेस वर्ल्ड में भारत की इकोनॉमी की रेजिलियंस की चर्चा होती है। लोग अक्सर पूछते हैं कि दुनिया में इतनी अनिश्चितता है, ग्लोबल इकोनॉमी भी मुश्किलों में है, तो ऐसे में भारत 8% से अधिक की ग्रोथ कैसे अचीव कर रहा है? मैं आपको इसका बड़ा रीजन बताता हूं। असल में बीते 11 वर्षों के दौरान भारत ने सिर्फ पॉलिसी नहीं बदली है, भारत ने
अपना इकोनॉमिक डीएनए बदला है। ओमान भारत मैत्री विषये सहैव प्रधानमन्त्रिणा उक्तं यत् द्वयोः देशयोः सम्बन्धाः इतोपि सुदृढाः जायमानाः इति ध्रुवम्। आज हम विश्वास के साथ कह सकते हैं कि समंदर की लहरें बदलती हैं, मौसम बदलते हैं, लेकिन भारत ओमान की दोस्ती हर मौसम में और मजबूत होती है और हर लहर के साथ नई ऊंचाई को छूती है। राजधानीं नवदिल्लीं प्रत्यागतः प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्याम् आयोक्ष्यमाणस्य विश्वस्वास्थ्यसङ्घटनस्य द्वितीयस्य वैश्विकपारम्परिकचिकित्साशिखरसम्मेलनस्य समापनसमारोहे भागं गृह्णीयात्। अत्रावसरे प्रधानमन्त्री तत्र उपस्थितां जनसभाम् अपि सम्बोधयेत्। एतेन सहैव प्रधानमन्त्री आयुषक्षेत्राय निर्मितं प्रमुखम् आङ्किकीय वेब सङ्कुलं समेत्य अनेकमहत्त्वपूर्णानाम् आयुषपदक्षेपाणां शुभारम्भमपि कुर्यात्। लोकसभायां ततः राज्यसभायाम् अपि ह्यः ऐषमः विकसित भारत जी रामजी इत्याख्यं विधेयकम् अभ्युपगतम् अभवत्। तावत् केन्द्रीय कृषि ग्रामीण विकास मंत्री शिवराज सिंह चौहानः एतत् विधेयकाश्रितायाः सञ्जातचर्चायाः क्रमे उत्तरं प्रयच्छन् अवदत् यत् निम्नसदनेन एतत् विधेयकं ध्वनिमतेन पारितं। सम्बद्धायाम् एतस्यां हि चर्चायाम् 98 संख्याकाः सदस्याः सम्मिलिताः अभवन्। वस्तुतः विधेयकमेतत् महात्मा गांधी राष्ट्रीय ग्रामीण रोजगार गारंटी अधिनियम इत्येतस्य स्थाने समानीतमस्ति। ऐषमः विकसित भारत जी रामजी इत्येतद् विधेयकस्य उद्देश्यं हि विकसित भारत एट 2047 इत्येतस्य लक्ष्यस्य अनुगुणं किं वा राष्ट्रीय प्रयोजनस्य अनुरूपं ग्रामीण विकास संरचनायाः स्थापनम् इति अस्ति। विधेयकस्य एतस्य अन्तर्गतं ग्रामीण परिवारेभ्यः 25,100 दिनावधिकस्य श्रमस्य वृत्त्यवसरस्य आश्वस्तिः लभ्यमाना स्यात्। अथ शक्तीकरण विकासादिकेषु प्रसङ्गेषु युगपद्योगः अपि प्रदीयमानः भवेत्। इतोपि ध्यातव्यतथ्यम् एतद् यत् एतस्य विधेयकस्य अन्तर्गतं जलसुरक्षा ग्रामीण संरचना जीविका संवलितेषु आपदानिवारणकार्येषु लक्ष्यं प्रहितमस्ति। लोकसभायां विकसित भारत जी रामजी इत्येतत् विधेयकम् आश्रित्य चर्चायाः उत्तरक्रमे केन्द्रीय कृषक कल्याण मंत्री वस्तुतः शिवराज सिंह चौहानः उक्तवान् यत् महात्मा गान्धीवर्यः अस्माकम् आदर्शभूतः अथ अस्माकं प्रेरणा अपि। तस्य च प्रेरकवचनमासीत् यत् ग्रामाः भारतस्य आत्मभूताः, अत एव ग्रामाणां विकासः अस्माकं प्रशासनस्य वैचारिककेन्द्रे स्थापितः अस्ति इति। केन्द्रीय ग्रामीण विकास मंत्री अग्रे इतोपि उक्तवान् यत् योजनानाम् इष्टनामस्थापनस्य स्वभावः तु कांग्रेस दलस्य एव। अत एव विद्यालय महाविद्यालय चिकित्सालयानां नामानि एतेन दलेन नेहरू इंदिरा राजीव गांधी इत्येतैः एव साक्षात् सम्बद्धानि विहितानि आसन्। ये कह रहे थे कि किस सनक में ये नाम बदल रहे हैं। सनक की बात की थी, सनक में हम नहीं हैं, सनक में मोदी सरकार नहीं है। नाम रखने की सनक तो कांग्रेस की है माननीय अध्यक्ष महोदय। कितनी योजनाओं के नाम महात्मा गांधी के नाम पे आपने रखे। माननीय अध्यक्ष महोदय, इन नाम महात्मा गांधी के नाम पर नहीं रखे, इन नाम केवल नेहरू परिवार के नाम पर रखने का पाप किया। परमाणु ऊर्जा विभाग राज्य मंत्री डॉक्टर जितेन्द्र सिंहः राज्यसभायां नाभिकीयोर्जा सन्धारणीय दोहनाभिवर्धन विधेयकं सम्प्रस्तुतवान्। एतत् विधेयकम् आलक्ष्य असौ उक्तवान् यत् नाभिकीयोर्जार्थम् आयव्ययकं हि सकलं 14,200 वर्षे 97,863 रूप्यकाणि आसन्। तदेव वर्तमानसमये सम्बद्धम् आयव्ययकं 83,437 कोटि रूप्यकाणि यावत् समङ्कितानि। अर्थात् प्रतिशतं 7,100 वृद्धिः एतदर्थं सञ्जाता। 17,200 वर्षे प्रशासनेन 10 नाभिकीयोर्जा संयन्त्राणि स्थापितानि
आसन्। एतस्मिन्नेव क्रमे नाम एतस्मिन् वर्षे सेप्टेम्बर् मासे 4 नवीनानां नाभिकीयोर्जासंयन्त्राणां स्थापना जाता इति विशेषः। Before 2014 or 2013-14, the budget of Atomic Energy Department was just 13,879 crore, which is now increased in the current year to 37,483 crore, nearly 107.07% hike. In 2015, this government took another heroic decision and opened up the nuclear sector to joint ventures, but joint ventures limited only to the PSUs, not to the private. In 2017, for the first time in a single cabinet decision, a bulk approval was given to set up 10 reactors. सेना प्रमुखः जनरल उपेन्द्र द्विवेदी इत्यसौ जापान ग्राउंड सेल्फ डिफेंस फोर्स इत्येतेन समायोजितं तृतीयं स्थल सेना शिखर सम्मेलनम् आभासीय माध्यमेन संबोधितवान्। एतस्मिन् सम्मेलने ऑस्ट्रेलिया, जापान, फिलीपीन्स, मलेशिया, संयुक्त राज्य अमेरिका देशानां सेना प्रमुखान् समेत्य वरिष्ठ सैन्य अधिकारिणः सहभागं वहितवन्तः। तावत् स्वीये संबोधने जनरल द्विवेदी इत्यसौ हिंद प्रशांत क्षेत्रे स्थलसैन्य सहयोगं संवर्धयितुम् एकिगाई इत्येतस्य प्रारूपस्य प्रस्तावम् उपस्थापितवान्। सेना प्रमुखः प्रभाविनः सैन्य सहयोगस्य प्रमुखस्य स्तम्भत्रयस्य विषये अपि विशिष्य उक्तवान्। SIR इत्येषा गहन पुनरीक्षण प्रक्रिया देशस्य विभिन्नेषु राज्येषु प्रवर्तमाना अस्ति। तावत् पश्चिमबंगालराज्ये एतां प्रक्रियाम् आलक्ष्य संघर्षः जायमानः एव। एतस्मिन्नेव क्रमे भारतीय निर्वाचन आयोगेन राज्यस्य एतस्य मुख्य निर्वाचनाधिकारिणः कार्यालये केन्द्रीय बलानि नियुक्तानि सन्ति। एष पदक्षेपः सुरक्षा स्थितिम् अवलम्ब्य समुत्थापितः अस्ति इति अवधातव्यम्। बांग्लादेशे पुनरपि हिंसा जाता अस्ति। युवनेतुः उस्मान हादी इत्येतस्य मृत्योः पश्चात् तत्र विरोधप्रदर्शनं जातं, यत्पश्चात् उग्रतः उग्रतरम् अभवत्। बांग्लादेशस्य चट्टोग्रामे भारतीय सहायकोच्चायोगस्य पार्श्वे सविध्वंसम् आक्रमणमपि अभवत्। तत्रत्या तावत् सुरक्षायाः स्थितिः चिन्त्या अस्ति। तावत् सुरक्षास्थितिं निध्याय राजनय सम्बद्धाधिकारिणाम् आवासान् परितः सुरक्षाव्यवस्थाः अपि इतोपि दृढाः विहिताः सन्ति। साम्प्रतं क्रीडावार्ता। क्रिकेट क्रीडायाः 20-20 प्रारूपसमन्वितायां पञ्चस्पर्धा संवलितायां शृङ्खलायां भारत दक्षिण अफ्रीका देशयोः मध्ये अद्य पञ्चमी स्पर्धा स्यात्। एषा स्पर्धा अहमदाबादनगरे क्रीडिता भवेत्। तावत् एकस्पर्धाजयविरुद्धं भारतं शृङ्खलायां स्पर्धाद्वयं विजित्य अग्रेसरमस्ति। स्पर्धामेतां विजित्य भारतं शृङ्खलामपि जेतुं सर्वथा प्रयत्नं कुर्यात्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।